अथ श्रीमद्देवी भागवती महापुराणे गायत्री हृदयम् नारद उवाच भगवन्देवदेवेश भूतभव्य जगत्प्रभो कवचं च श्रुतं दिव्यं गायत्री मंत्रविग्रहं अधुना श्रोतुमिच्छामि गायत्री हृदयं परं यद्धारणाद् भवेत् पुण्यं गायत्री जपतोखिलम् श्रीनारायण उवाच देव्याश्च हृदयं प्रोक्तं नारदाथर्वणि स्फुटं तदेवाहं प्रवक्ष्यामि रहस्यादिरहस्यकं विराट्रूपां महादेवीं गायत्रीं वेदमातरं ध्यात्वा तस्यास्पथांगेषु ध्यायेदेताश्च देवता पिण्डब्रह्माण्डयोरज्ञाद्भावयेत् स्वतनौ तथा देवी रूपे निजे देहे तन्मयत्वाय साधकः नादेवोऽभ्यर्चये देवमिति वेदविदो विदुः ततो भेदाय काये स्वे भावये देवता इमाः अथ तत्सम्प्रवक्ष्यामि तन्मयत्वमयो भवेत् गायत्री हृदयस्याप्यहमेव ऋषिः स्मृतः गायत्री छन्द उद्दिष्टा देवता परमेश्वरी पूर्वोक्तेन प्रकारेण कुर्यादङ्गानि षट्क्रमात् आसने विजने देशे ध्यायेदेकाग्रमानसः अथार्थन्यासः द्यौमूर्ध्नि दैवतं दन्तपङ्क्तावश्विनौ उभे सन्धि चौष्ठौ मुखमग्निः जिह्वा सरस्वती ग्रीवायां तु बृहस्पतिः स्तनयोर्वसवोष्टौ बाहोर्मरुतः हृदये पर्जन्यः आकाशमुदरं नाभावन्तरिक्षं कट्योरिन्द्राग्नि जघनी विज्ञानघनः प्रजापतिः कैलासमलये बुरु विश्वे देवा जान्वोः जङ्घायां कौशिकः गुह्यमयने ऊरूपितरः पादौ पृथिवी वनस्पतयोऽङ्गुलीषु ऋषयो रोमाणि नखानि मुहूर्तानि हस्थिषु ग्रह असृङ्मां समृतवः संवत्सरा वै निमिषम् अहोरात्रावादित्यश्चन्द्रमाः प्रवरां दिव्यां गायत्रीं सहस्रनेत्रां शरणमहं प्रपद्ये ॐ तत्सवितुर्वरेण्याय नमः ॐ तत्पूर्वाजयाय नमः तत्प्रातरादित्याय नमः तत्प्रातरादित्यप्रतिष्ठायै नमः प्रातरधियानो रात्रिकृतं पापं नाशयति सायमधियानो दिवसकृतं पापं नाशयति सायं प्रातरधियान अपापो भवति सर्वतीर्थेषु स्नातो भवति सर्वैर्देवैर्ज्ञातो भवति अवाच्य वचनात् पूतो भवति अभक्ष्य भक्षणात् पूतो भवति
अभोज्य भोजनात् पूतो भवति, अचोष्य चोषणात् पूतो भवति, असाध्य साधनात् पूतो भवति, दुष्प्रतिग्रह शत सहस्रात् पूतो भवति, सर्वप्रतिग्रहात् पूतो भवति, पंक्तिदूषणात् पूतो भवति, आनृतवचनात् पूतो भवति, अथा ब्रह्मचारी ब्रह्मचारी भवति, अनेन हृदयेनाधीतेन क्रतुसहस्रेणीष्टं भवति, षष्टिशतसहस्रगायत्र्या जप्यानि फलानि भवन्ति, अष्टो ब्राह्मणान् सम्यग्राहयेत् तस्य सिद्धिर्भवति, य इदं नित्यमधीयानो ब्राह्मणप्रातशुचिः सर्वपापै प्रमुच्यते इति ब्रह्मलोके महीयते। इत्याह भगवान् श्रीनारायणः। अथ श्रीमद्देवी भागवते महापुराणे गायत्री हृदयम्। नारद उवाच, भगवन् देवदेवेश भूतभव्य जगत्प्रभो, कवचं च श्रुतं दिव्यं गायत्री मंत्रविग्रहम्। अधुना श्रोतुमिच्छामि गायत्री हृदयं परम्, यद्धारणाद् भवेत् पुण्यं गायत्री जपतोखिलम्। श्रीनारायण उवाच, देव्याश्च हृदयं प्रोक्तं नारदाथर्वणि स्फुटम्, तदेवाहं प्रवक्ष्यामि रहस्यातिरहस्यकम्। विराट्रूपां महादेवीं गायत्रीं वेदमातरं ध्यात्वा तस्यास्त्वथांगेषु ध्यायेदेताश्च देवता। पिण्डब्रह्माण्डयोरज्ञात् भावयेत् स्वतनौ तथा, देवीरूपे निजे देहे तन्मयत्वाय साधकः। न देवोऽभ्यर्चये देवमिदे वेदविदो विदुः, ततो भेदाय काये स्वे भावये देवता इमाः। अथ तत्सं प्रवक्ष्यामि तन्मयत्वमयो भवेत्, गायत्री हृदयस्याप्यहमेव ऋषिः स्मृतः। गायत्री छन्द उद्दिष्टा देवता परमेश्वरी, पूर्वोक्तेन प्रकारेण कुर्यादङ्गानि षट्क्रमात्। आसने विजने देशे ध्यायेदेकाग्रमानसः। अथार्थन्यासः द्यौमूर्ध्नि दैवतं, दन्तपङ्क्तावश्विनौ उभे सन्धि चौष्ठौ, मुखमग्निः जिह्वा सरस्वती, ग्रीवायां तु बृहस्पतिः, स्तनयोर्वसवोष्टौ बाहोर्मरुतः, हृदये पर्जन्यः आकाशमुदरं, नाभावन्तरिक्षं कट्योरिन्द्राग्नी, जघनी विज्ञानघनः प्रजापतिः, कैलासमलये बुरु, विश्वे देवा जान्वोः, जङ्घायां कौशिकः, गुह्यमयने ऊरूपितरः, पादौ पृथिवी, वनस्पतयोऽङ्गुलीषु ऋषयो रोमाणि,
नखानि मुहूर्तानि हस्तिषु ग्रह अशृङ्मां समृतवः संवत्सरा वै निमिषम् अहोरात्रावादित्यश्चन्द्रमाः प्रवरां दिव्यां गायत्रीं सहस्रनेत्रां शरणमहं प्रपद्ये। ॐ तत्सवितुर्वरेण्याय नमः। ॐ तत्पूर्वाजयाय नमः। तत्प्रातरादित्याय नमः। तत्प्रातरादित्यप्रतिष्ठायै नमः। प्रातरधियानो रात्रिकृतं पापं नाशयति। सायमधियानो दिवसकृतं पापं नाशयति। सायं प्रातरधियान अपापो भवति। सर्वतीर्थेषु स्नातो भवति। सर्वैर्देवैर्ज्ञातो भवति। अवाच्य वचनात् पूतो भवति। अभक्ष्य भक्षणात् पूतो भवति। अभोज्य भोजनात् पूतो भवति। अचोष्य चोषणात् पूतो भवति। असाध्य साधनात् पूतो भवति। दुष्प्रतिग्रहशतसहस्रात् पूतो भवति। सर्वप्रतिग्रहात् पूतो भवति। पंक्तिदूषणात् पूतो भवति। आनृतवचनात् पूतो भवति। अथा ब्रह्मचारी ब्रह्मचारी भवति। अनेन हृदयेनाधीतेन क्रतुसहस्रेणीष्टं भवति। षष्टिशतसहस्रगायत्र्या जप्यानि फलानि भवन्ति। अष्टो ब्राह्मणान् सम्यग्राहयेत् तस्य सिद्धिर्भवति। य इदं नित्यमधीयानो ब्राह्मणप्रातशुचिः सर्वपापैः प्रमुच्यते इति ब्रह्मलोके महीयते। इत्याह भगवान् श्रीनारायणः। अथ श्रीमद्देवी भागवते महापुराणे गायत्री हृदयम्। नारद उवाच भगवन् देवदेवेश भूतभव्य जगत्प्रभो कवचं च श्रुतं दिव्यं गायत्री मंत्रविग्रहम् अधुना श्रोतुमिच्छामि गायत्री हृदयं परम् यद्धारणाद् भवेत् पुण्यं गायत्री जपतोखिलम्। श्रीनारायण उवाच देव्याश्च हृदयं प्रोक्तं नारदाथर्वणि स्फुटम् तदेवाहं प्रवक्ष्यामि रहस्यादिरहस्यकं विराट्रूपां महादेवीं गायत्रीं वेदमातरं ध्यात्वा तस्यास्त्वथांगेषु ध्यायेदेताश्च देवता। पिण्डब्रह्माण्डयोरज्ञाद्भावयेत् स्वतनौ तथा देवीरूपे निजे देहे तन्मयत्वाय साधकः नादेवोऽभ्यर्चये देवमिति वेदविदो विदुः ततो भेदाय काये स्वे भावये देवता इमाः। अथ तत्संप्रवक्ष्यामि तन्मयत्वमयो भवेत् गायत्री हृदयस्याप्यहमेव ऋषिः स्मृतः। गायत्री छन्द उद्दिष्टा देवता परमेश्वरी पूर्वोक्तेन प्रकारेण
कुर्यादंगानि षट्क्रमात् आसने विजने देशे ध्याये देकाग्रमानसः अथार्थन्यासः द्यौमूर्ध्नि दैवतं दन्तपंतावश्विनौ उभे सन्धि चौष्ठो मुखमग्निः जिह्वा सरस्वती ग्रीवायां तु बृहस्पतिः स्तनयोर्वसवोष्टौ बाहोर्मरुतः हृदये पर्जन्यः आकाशमुदरं नाभावन्तरिक्षं कट्योरिन्द्राग्नि जघनी विज्ञानघनः प्रजापतिः कैलासमलये बुरु विश्वे देवा जान्वोः जंघायां कौशिकः गुह्यमयने ऊरू पितरः पादौ पृथिवी वनस्पतयोऽङ्गुलीषु ऋषयो रोमाणि नखानि मुहूर्तानि हस्तिषु ग्रहा असृङ्मां समृतवः संवत्सरा वै निमिषम् अहोरात्रावादित्यश्चन्द्रमाः प्रवरां दिव्यां गायत्रीं सहस्रनेत्रां शरणमहं प्रपद्ये ॐ तत्सवितुर्वरेण्याय नमः ॐ तत्पूर्वाजयाय नमः तत्प्रातरादित्याय नमः तत्प्रातरादित्यप्रतिष्ठायै नमः प्रातरधियानो रात्रिकृतं पापं नाशयति सायमधियानो दिवसकृतं पापं नाशयति सायं प्रातरधियान अपापो भवति सर्वतीर्थेषु स्नातो भवति सर्वैर्देवैर्ज्ञातो भवति अवाच्य वचनात् पूतो भवति अभक्ष्य भक्षणात् पूतो भवति अभोज्य भोजनात् पूतो भवति अचोष्य चोषणात् पूतो भवति असाध्य साधनात् पूतो भवति दुष्प्रतिग्रहशतसहस्रात् पूतो भवति सर्वप्रतिग्रहात् पूतो भवति पंक्तिदूषणात् पूतो भवति अनृतवचनात् पूतो भवति अथा ब्रह्मचारी ब्रह्मचारी भवति अनेन हृदयेनाधीतेन क्रतुसहस्रेणीष्टं भवति षष्टिशतसहस्रगायत्र्या जप्यानि फलानि भवन्ति अष्टो ब्राह्मणान् सम्यग्राहयेत् तस्य सिद्धिर्भवति य इदं नित्यमधीयानो ब्राह्मणप्रातशुचिः सर्वपापैः प्रमुच्यते इति ब्रह्मलोके महीयते इत्याह भगवान् श्रीनारायणः।